सरस्वती नृत्यतु वाचि में सदा सुप्रभातम स्वागतम शुभ स्वागतम सर्वेभ्यः छात्रेभ्यः। दशमी कक्षायाः द्वितीयः पाठः अस्ति बुद्धिर्बलवती सदा। प्रिय छात्राः, अस्य पाठस्य प्रत्येकस्यापि अनुच्छेदस्य आदर्शवाचनम् अनुवाचनं तस्य अर्थावगमः अस्माभिः सम्यक् सम्पादितः अस्ति। अद्य वयम् एतस्य पाठस्य अभ्यासं करिष्यामः। My dear students, welcome to online classes. In class 10th second lesson, the name of the lesson is Buddhir Bhalavati Sada. All of you thoroughly read the lesson. I hope all of you understood this lesson very well. In today's class, we are going to discuss about the exercises given in the textbook. बुद्धिर भलवती सदा। इदानीम् अभ्यासं तावत् पश्यामः। प्रथमं तावत् शब्दार्थान् पश्यामः। भार्या पत्नी पुत्रद्वयोपेत पुत्रद्वयेन सहित। अहं केवलं संस्कृते पठामि, यत् आवश्यकं तत् आङ्ग्लभाषायां हिंदी भाषायां च वक्ष्यामि। उपेता युक्ता अथवा सर्वं पठामि वा? युक्तम् along with। कानने वने अरण्ये विपिने इत्यादीनि पर्यायपदानि। ददर्श अपश्यत्। अनन्तरं दार्ष्ट्यात् दृष्टभावात् दिठाई से वित औडुकसि। चपेटया करप्रहारेण, करः नाम हस्तः भवति। प्रहृत्या ताडयित्वा इत्यर्थः, प्रहारं कृत्वा। जगादा उक्तवती इत्यर्थः, टोल्ड। कलहः विवादः न तु विवाहः, विवादः। कलहः कोलाहलः विवादः। अनन्तरं विभज्य विभागं कृत्वा अथवा विभक्तं कृत्वा। लक्ष्यते अन्विष्यते प्राप्यते विल सर्च। व्याघ्रमारी व्याघ्रं मारयति इति व्याघ्रमारी। क्षम्यताम्, अन्येषामपि स्वरः आगच्छति, अत्र अहं निस्सहायकोऽस्मि। नष्टः मृतः। भामिनी, भामिनी नाम भामिनी रूपवती स्त्री। अहं तु केवलं स्त्री इति उक्तवान्, अत्र रूपवती स्त्री, ब्यूटिफुल लेडी। जम्बूकः शृगालः। गूढप्रदेशं गुप्तप्रदेशं रहस्यस्थानं। गृहीतकरजीवितः। हस्ते प्राणान् नीत्वा, होल्ड, रिस्किंग लाइफ। आवेदितं विज्ञापितं, बताया, रिवील्ड, कन्वेड। प्रत्यक्षं समक्षं, सामने, इन फ्रंट ऑफ आइज। सात्मपुत्रौ, सा अधिकम् आत्मनः पुत्रौ, आत्मनः पुत्राभ्यां सहिता सात्मपुत्रौ। एकैकशः, एकम् एकं कृत्वा, एक एक करके, वन बाय वन। अत्तुं भक्षयितुं, खादितुं, खाने के लिए। कलहायमानं, मानौ, कलहं कुर्वन्तौ। प्रहरन्ति, प्रहारं कुर्वाणा। पश्यन्तु, कृ शब्दस्य शत्रुप्रत्यये पुल्लिङ्गे कुर्वन् इति भवति। Many of you may be getting that how this kurva has come. कुर्वन्, कुर्वन्तौ, कुर्वन्तः, कुर्वन्तं, कुर्वन्तौ, कुर्वतः, कुर्वता। कुर्वभ्यां, कुर्वद्भिः तृतीया विभक्ति। प्रहारं कुर्वाणा, कुर्वन्, कुर्वन्ति, कुर्वाणा इति समानार्थकं शब्दः भवति। ईक्षते पश्यति इति अर्थः। वेला नाम समयः, समयः नाम कंडीशन। भवन्तः जानन्ति एव, बिलस्य वाणी न कदापि मे श्रुता इत्यत्र वदति।
यत् मया त्वया सह समयः कृतोऽस्ति। समयः कंडीशन, यदा अहं बहिस्तात् आगमिष्यामि तदा त्वं माम् आकारयिष्यसि, अन्यथा अहं द्वितीयं बलं यास्यामि इति वदति। समयः नाम कंडीशन, निबन्धनम् इति अस्ति। अनन्तरम् आक्षिपन्ति, आक्षेपं कुर्वाण, आक्षेप करती, भर्त्सना करती हुई। अनन्तरं तर्जयन्ती, तर्जनं कुर्वाण, धमकाती हुई, डांटती हुई, थ्रेटनिंग। आक्षिपन्ति is scolding. Do you know the difference between scolding and threatening? Higher condition. Vishwasya, Vishwasya. See, this is what you have to observe in the now MCQs. Very, very important, my dear students. If you read automatically wrong, that will lead to lose your marks. See, just now what has happened? Vishwasya means different meaning. Vishwasya mean different. Vishwasya words. Vishwasya making you to believe. समाश्वस्य विश्वास दिलाकर, assuring. तूर्णं शीघ्रं भयंकर, भयं करोति इति भयंकर। गलबद्ध, गले बद्ध शृगालः, गले में बांधे हुए शृगाल वाला, शृगालकः। एवं अन्वयः अस्माभिः पठितः अस्ति। अद्य अभ्यासं पठामः। एकपदेन उत्तरता श्रूयते इति चिन्तयामि। प्रथमः प्रश्नः, प्रत्युष पांडे उत्तरं ददाति। बुद्धिमती कुत्र व्याघ्रं ददर्श? प्रत्युष पांडे उत्तरं वदतु। प्रत्युष पांडे नास्ति? अस्ति सर। उत्तरं वदतु। कुत्र ददर्श? नास्ति उत्तरं। किञ्चित् उच्चैः वदतु, बहिः ओसफ् सर् अपि पाठयन् अस्ति। कानने सर। कानने, उत्तमं। द्वितीयः प्रश्नः कार्तिक पाटिलाय। भामिनी कया विमुक्ता? कार्तिकः। सर विमुक्ता मीन्स विमुक्ता फ्री, गेटिंग फ्री। मुच्यते, विमुक्ता, मुक्ति ही, गेटिंग फ्रीड फ्रॉम। अशुद्धं व्याघ्रात्, व्याघ्रात् विमुक्ता नास्ति। अन्यः कोऽपि? निजबुद्ध्या। कस्मात् विमुक्ता? पंचमी विभक्ति। भयात्। उत्तमं, उत्तरम् अस्ति भयात्। तृतीयः प्रश्नः, एषः प्रश्नः अस्ति अस्माकं प्रशान्ताय। सर्वदा सर्वकार्येषु का बलवती? अतीव सरलः प्रश्नः। बुद्धि। बुद्धिः। बुद्धि सर। बुद्धिः। अनन्तर प्रश्नः अस्ति अस्माकं निखिलाय। व्याघ्रः कस्मात् बिभेति? व्याघ्रः कस्मात् बिभेति? निखिलः। मानुषात्। मानुषात्, समीचीनम्, अतीव उत्तमं। मानुषात्। अनन्तर प्रश्नः अस्ति अमर अक्कलवाडी। प्रत्युत्पन्नमतिः बुद्धिमती किम् आक्षिपन्ति उवाच? कम् आक्षिपन्ति? whom she was scolding? तदेव उत्तरं वदतु। कम् आक्षिपन्ति? स्पष्टं वदतु, उत्तरं शुद्धमस्ति। जम्बूकः। जम्बूकम् इति अस्ति। जम्बूकं, शृगालं, जम्बूकं द्वयमपि शुद्धमेव। अवगतम्? एवम् अस्माभिः पञ्चप्रश्नानाम् उत्तराणि प्राप्तानि सन्ति।
तद् अग्रे इदानीं शैलेशः उत्तरं वदति। अधोलिखितानां प्रश्नानाम् उत्तराणि संस्कृतभाषया पूर्णवाक्येन उत्तरत। शैलेशः प्रथमः प्रश्नः, बुद्धिमती केन उपेता पितृगृहं प्रति चलिता? सर् पुत्रद्वयो पूर्णवाक्येन वदतु। बुद्धिमती पुत्रद्वयो द्वयेन पितृगृहं प्रति चलिता। केन इति स्थाने पुत्रद्वयेन इति स्थापयतु। पूर्णं वाक्यं पठतु। बुद्धिमती पुत्रद्वयेन पितृगृहं उपेता प्रति चलिता। बुद्धिमती पुत्रद्वयोपेता पितृगृहं समीचीनं। प्रति चलिता। अनन्तरप्रश्नः अस्ति, कः अस्ति अनन्तरं? रवितेजः अनन्तरप्रश्नस्य उत्तरं ददाति। व्याघ्रः किं विचार्य पलायितः? रवितेजः उत्तरं वदतु। व्याघ्रः किं विचार्य पलायितः? द्वौ बालकौ बिभेषि कारणात् पलायितः। नास्ति, अशुद्धम्। वदतु वदतु कः वदति? प्रशान्तः। वदतु। कश्चित् इयं व्याघ्रमारी इति मत्वा पलायितः। सम्यक्। काचिदियं व्याघ्रमारी, व्याघ्रः सम्यक्। काचिदियं व्याघ्रमारी इति मत्वा, अथवा मत्वा इति स्थाने विचार्य, काचित् व्याघ्रमारी इयम् इति विचार्य पलायिता। शोभनं। अनन्तरप्रश्नः अपि रवितेजमेव पृच्छामि। लोके महतो भयात् कः विमुच्यते? रवितेजः वदतु। लोके महतो भयात् कः मुच्यते? यथा अभिमन्यु उक्तवान्, इदानीम् अफ्गानिस्ताने महत् भयम् अस्ति। कः मुच्यते? व्याघ्रः। व्याघ्रः? व्याघ्रः नास्ति, बुद्धिमान्। बुद्धिमान्। सम्यक्। पूर्णवाक्येन वदतु शैलेश। लोके महतो भयात् बुद्धिमान् मुच्यते। सम्यक्, अतीव शोभनम्। अनन्तरप्रश्नः अस्ति सङ्कल्पाय। जम्बूकः किं वदन् व्याघ्रस्य उपहासं करोति? जम्बूकः भवान् कुतः भयात् पलायितः इति जम्बूकः वदन् व्याघ्रस्य उपहासं करोति। अतीव शोभनम्। अनन्तरप्रश्नः अस्ति साई ईश्वराय। बुद्धिमती शृगालं किम् उक्तवती? See, it is in the form of shloka. Now you should tell in the sentence. बुद्धिमती शृगालं किम् उक्तवती? भवन्तः सर्वे जानन्ति। साई ईश्वर अस्ति वा? नास्ति साई ईश्वरः। तन्मय उत्तरं वदतु भो। तन्मयः अपि नास्ति। कः उत्तरं वदति? जम्बुकाकृते सादा व्याघ्रात् परं प्रयुक्त पत्नमति स जम्बुका नास्ति। Can anybody tell it in English? Then we will try in Sanskrit. Sir, I will tell. Yes. Tell me. Hello. Please. बुद्धिमती शृगालः उक्तवती रे दूरतः
त्वया मह्यां पुरा व्याघ्रत्रयं दत्तम् वीक्षस्यापि अद्य एकम् अनियकतं यसि इति अधुना वद। इति अधुना यासि वद इति उक्तवती। इति उक्तवती। वेरी गुड, वेरी गुड, अतीव समीचीनं। भवद्भिः उत्तरम् एवं लेखनीयं। बुद्धिमती शृगालं रे धूर्तशृगाल पूर्वं त्वया मह्यं व्याघ्रत्रयं दत्तम् अद्य मां विश्वास्य एकं दत्वा कथं यासि वद इति उक्तवती। I hope got it all of you. सर्वे उत्तरं प्राप्तवन्तः? Yes, sir. अग्रे चलामः। इदानीम् अग्रिम अभ्यासः अस्ति स्थूलपदमाधृत्य प्रश्ननिर्माणं कुरुता इति। प्रथमं प्रश्नं करोति अस्माकम् आदित्य गोते। तत्र राजसिंहो नाम राजपुत्रः वसति स्म। आदित्य किं तत्र सम्यक्। तत्र किं नाम किं नाम राजपुत्रः वसति स्म। वेरी ब्यूटिफुल। द्वितीयं वदति शैलेशः। बुद्धिमती चपेटया पुत्रौ प्रहृतवती। बुद्धिमती कया पुत्रो प्रहृतवती। अतीव समीचीनं। प्रहृतवती। सम्यक्। अनन्तरं वदति कः अस्ति? अत्र अस्ति सात्विकबुल्लः। व्याघ्रं दृष्ट्वा धूर्तः शृगालः अवदत्। प्रश्ननिर्माणं करोतु सात्विकः। सर किं दृष्ट्वा धूर्तः शृगालः अवदत्। व्याघ्रः नपुंसकलिङ्गे अस्ति वा? एतत् शुद्धमेव। इफ् यू रैट इट इज करेक्ट ओनली, कम सर बट व्याघ्रम इति पुल्लिंगे अस्ति खलु? सो हाउ विल यू मेक अ क्वेश्चन? सात्विक। कम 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 दृष्ट्वा धूर्तः शृगालः अवदत्। नेक्स्ट अनन्तरं वदति सात्विक हिरेमठः। त्वं मानुषात् बिभेषि। All of you lost 2 marks because of this in the PT1, many of you. Tvam manushat bibeshi. Satvik hiremat asti va? Nasti. Vinayah uttaram अस्ति सर asti. Tarhi uttaram dadatu. विनय उत्तरं वदतु भो। त्वं कात् विभेषि। सर त्वं कात् विभेषि। कात् इति कथं भवति भो? कः कौके कं कौकान् केन काभ्यां कैः कस्मै काभ्यां केभ्यः? कस्मात्। हाँ, किं भवति? कस्मात्। कात् इति न भवति। खात् नाम पृथ्वी इति भवति। अन्तिमः प्रश्नः। विनयः उत्तरं ददाति। पुरा त्वया मह्यं व्याघ्रत्रयं दत्तं। मह्यं अहम् आवां वयं मां मा आवाम्नौ अस्मान्नः मया आवाभ्याम् अस्माभिः मह्यं मे। का विभक्तिः? चतुर्थी विभक्ति एकवचनं। कस्मै कस्मै शुद्धम् अस्ति। कस्मै इति। पुनरेकवारं पश्यामः। स्थूलपदम् आधृत्य प्रश्ननिर्माणं कुरुता। तत्र राजसिंहो नाम राजपुत्रः वसति स्म। प्रश्ननिर्माणं। तत्र किं नाम राजपुत्रः वसति स्म? सम्यक् उक्तवान् आदित्यः। बुद्धिमती चपेटया पुत्रौ प्रहृतवती। बुद्धिमती कया पुत्रौ प्रहृतवती। शुद्धं। व्याघ्रं दृष्ट्वा धूर्तः शृगालः अवदत्। कं दृष्ट्वा धूर्तः शृगालः अवदत्। चतुर्थवाक्यं। त्वं मानुषात् बिभेषि। त्वं कस्मात् बिभेषि। पंचमी विभक्ति। अनन्तरम् अन्तिमवाक्यमस्ति।
पुरा त्वया मह्यं व्याघ्रत्रयं दत्तम्। प्रश्ननिर्माणं भवति। पुरा त्वया कस्मै कस्मै व्याघ्रत्रयं दत्तम्। एवम् अद्य वयम् अभ्यासत्रयं सम्पादितवन्तः स्मः। धन्यवादाः।